श्रीविष्णुप्रार्थनास्तोत्रम् वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवं अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवं अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवं
अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवं अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवं अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं
यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते। वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवम् अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते। वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवम् अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं
वन्दे श्रीपतिमव्ययम्। इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते। वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं। नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने। क्षीरोदशायिनं देवम् अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं। गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं। त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं। यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात्। भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं। सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं। भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम्। इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते। वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं। नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने। क्षीरोदशायिनं देवम् अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं। गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं। त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं। यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात्। भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं। सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं। भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम्। इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते। वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं। नमो नारायणायाथ
पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवम् अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवम् अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवम् अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं
त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते। वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवं अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते। वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवं अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं
वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते। वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवम् अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते। वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवम् अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते। वन्दे विष्णुं जगन्नाथं
शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवम् अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवम् अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवम् अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं
गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवम् अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात् भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते वन्दे विष्णुं जगन्नाथं शङ्खचक्रगदाधरं पीताम्बरधरं देवं लक्ष्मीकान्तं दयानिधिं नमो नारायणायाथ पद्मनाभाय धीमते भक्ताभीष्टप्रदात्रे च सर्वलोकैकपालिने क्षीरोदशायिनं देवम् अनन्तशयनं प्रभुं योगिनां हृदये नित्यं ध्येयमेकं सनातनं गोविन्दं पुण्डरीकाक्षं माधवं मधुसूदनं वासुदेवं हृषीकेशं वन्दे दुःखविनाशनं त्रिविक्रमं जगद्व्याप्तं दैत्यदानवनाशनं धर्मसंस्थापनार्थाय सम्भूतं पुरुषोत्तमं यस्य नाम स्मृतिर्नित्यं नश्यन्ति व्याधयः क्षणात्
भयशोकविनाशाय तं विष्णुं प्रणमाम्यहं सुदर्शनधरं शान्तं कौस्तुभेन विराजितं वनमालावृतं देवं वन्दे लोकनमस्कृतं भक्तवत्सलमीशानं करुणासागरं विभुं सर्वसम्पत्प्रदं देवं वन्दे श्रीपतिमव्ययम् इदं स्तोत्रं पठेन्नित्यं श्रद्धाभक्तिसमन्वितः विष्णुलोकमवाप्नोति सर्वपापैः प्रमुच्यते। श्रीविष्णुप्रार्थनास्तोत्रम्।